आरभ्यते। आचार्यान् अनुरुन्धे कृपया पाठस्य आरम्भो भवतु इति। श्रीगुरुभ्यो नमः। एतावत्पर्यन्तं किं जातम् इति स्मर्तव्यं। यतोहि अयं विचारः क्रमेण गच्छति। तर्कशास्त्रे क्रोडपत्रम् इत्युच्यते। लघु अंशम् एकं स्वीकृत्य तस्य उपरि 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 कृत्वा सोमेन यजेत इत्यस्य वाक्यस्य बहुधा अन्वयः खलु परीक्ष्यते। तस्मात् एतावत्पर्यन्तं यदुक्तम् इति स्मृत्वा व्याख्यातुं शक्यते, तदा एव अवगन्तुं शक्यते। ननु अनुवादे अपि अस्ति मत्वर्थलक्षणा इति प्रश्नः इदानीम् उत्थापनीयः अस्ति। तर्हि इतः पूर्वं किमुक्तं स्यात्? अनुवादे मत्वर्थलक्षणा नास्ति इत्युक्तं। तदा खलु अयं प्रश्नः सम्भवति। एवं चिन्तितमासीत् अस्माभिः। सोमेन यजेत इत्यत्र धात्वर्थं यागम् अनूद्य सोममात्रं विधीयते इति स्वीक्रियताम्। यथा वा दध्ना जुहोति इति वाक्ये होममात्रम् अनूद्य दधिमात्रं विधीयते। दध्ना जुहोति इत्यत्र तत्र मत्वर्थलक्षणा अस्ति वा? नास्ति। तद्वदेव अत्रापि सोमेन यजेत इत्यत्र यागं मानान्तरेण प्राप्तं यागम् अनूद्य सोमद्रव्यमात्रं विधीयते इति यदा स्वीक्रियते तदा मत्वर्थलक्षणायाः अपेक्षा नास्ति। मत्वर्थलक्षणा कदा वक्तव्या? सोमपदस्य सोमवान् इत्यर्थः अपेक्षितश्चेत् मत्वर्थलक्षणा वक्तव्या। इदानीं तस्य अपेक्षा एव नास्ति, यतः सोमपदस्य सोम इत्येव अर्थः। सोम एव विधीयते, न तु सोमवान्। अतः यदा यागम् अनूद्य तत्र किञ्चित् द्रव्यं वा यत्किञ्चित् विधीयते, तादृशस्थले मत्वर्थलक्षणायाः अपेक्षा एव नास्ति इति उक्तम्। तदानीं तदुपरि अयं प्रश्नः उत्थाप्यते, ननु अनुवादे अपि अस्ति मत्वर्थलक्षणा इति। धात्वर्थः अनूद्यते यदा, तदानीं मत्वर्थलक्षणा नास्ति इति भवता उच्यते वा? तदयुक्तं। यतः धात्वर्थः अनूद्यते चेदपि मत्वर्थलक्षणा भवत्येव। कथम् एवं ज्ञायते इत्युक्ते तन्त्रवार्तिके एवं श्लोकः वर्तते। विधाने वा अनुवादे वा यागः करणमिष्यते तत्समीपे तृतीयान्तस्तद्वाचित्वं न मुञ्चति इति। विधाने वा अनुवादे वा यागः करणम् इष्यते। यागस्य इत्युक्ते धात्वर्थस्य। धात्वर्थः यागो वा होमो वा यत्किञ्चित् भवतु। यागस्य यस्मिन् वाक्ये विधानं क्रियते, यस्मिन् वाक्ये यागम् अनूद्य अन्यस्य विधानं क्रियते, यथा कथञ्चित् भवतु, यागस्य करणत्वमेव इष्यते। यागस्य करणत्वमेव इष्यते इत्युक्ते धात्वर्थः करणत्वेनैव अन्वेति इति वार्तिकस्य आशयः अस्माकं प्रतीयते। वस्तुगत्या अस्य वार्तिकस्य अर्थः एवं न भवति इति अग्रे खण्डनं क्रियते। परन्तु इदानीम् अस्माभिः पूर्वपक्षः वक्तव्यः। पूर्वपक्षकथनकाले किं कर्तव्यम् इत्युक्ते अस्य वार्तिकस्य यथाश्रुतम् अर्थं स्वीकृत्य गन्तव्यम्। तदानीम् एवम् अर्थः लभ्यते। विधाने वा अनुवादे वा यागः करणमिष्यते इति। अस्य अर्थः भवति, संक्षेपेण उच्यते चेत् सर्वत्रापि धात्वर्थस्य भावनायां करणत्वेनैव अन्वयो भवति, न तु प्रकारान्तरेण।
तत् वाक्यं धात्वर्थस्यैव विधायकं भवतु अथवा धात्वर्थम् अनूद्य अन्यस्य कस्यचित् विधायकं भवतु, उभयथा अपि धात्वर्थस्य भावनायां करणत्वेनैव अन्वयः वक्तव्यः। एतत् किमर्थं प्रकृते उक्तम् इत्युक्ते तदेव अग्रिमेण पादेन उच्यते। अग्रिमेण पादेन तत्समीपे तृतीयान्तस्तद्वाचित्वं न मुञ्चति इति। यागस्य धात्वर्थस्य करणत्वेनैव अन्वयः, तर्हि तत् समीपे यत् तृतीयान्तं किमपि पदं भवति तस्य तृतीयान्तस्य पदस्यापि धात्वर्थः वक्तव्यः। धात्वर्थपर्यन्तं तस्य अर्थो वक्तव्यः। यतोहि तृतीयान्तपदस्य यः अर्थः तस्य धात्वर्थे अन्वयः कर्तव्यः। तृतीयान्तपदस्य तृतीयान्तपदार्थस्य धात्वर्थे अन्वयः कर्तव्यः। तर्हि किं कर्तव्यम् इत्युक्ते तृतीयान्तपदस्य मत्वर्थलक्षणा स्वीकर्तव्या, अन्या गतिर्नास्ति। सम्यक् पश्यतु। दध्ना जुहोति इत्यत्र होमः धात्वर्थः, तस्य करणत्वेन अन्वयः कर्तव्यः। तर्हि होमेन भावयेत् इत्यर्थो लभ्यते। इदानीं तत्समीपे तृतीयान्तं पदम् एकमस्ति। तत्समीपे तृतीयान्तः शब्दः कः वर्तते? दध्ना इति शब्दः। दध्ना इति शब्दस्यापि तत्र धात्वर्थे अभेदान्वयः कर्तव्यः, शब्दस्य इत्युक्ते शब्दार्थस्य। तर्हि किं न इत्यस्य दधिमता इत्यर्थो वक्तव्यः, अन्यथा गतिर्नास्ति। तत्समीपे उपपदं यदस्ति उपपदार्थस्य धात्वर्थे अभेदेन अन्वयः कर्तव्यश्चेत् किं कर्तव्यं? दधिमता इत्यर्थो वक्तव्यः। अन्या गतिर्नास्ति इति वार्तिककारः साक्षात् वदति। तेषां वचनम् उल्लङ्घ्य भवान् एवं कथं वदति इति पूर्वपक्षी पृच्छति। एवञ्च गुणविधानं वा क्रियताम्, गुणविधानं वा क्रियताम्, धात्वर्थविधानं वा क्रियतां, सर्वत्रापि धात्वर्थस्य करणत्वेनैव अन्वयः इति शास्त्रे नियमः अस्ति इति पूर्वपक्षिणां प्रश्नः। तथा च विशिष्टविधौ इव गुणविधौ अपि अस्त्येव मत्वर्थलक्षणा इति चेत् इति प्रश्नः। विशिष्टविधौ मत्वर्थलक्षणा अस्ति इति सर्वेषां सम्मतं, परन्तु गुणविधौ गुणविधिस्वीकारे मत्वर्थलक्षणा न भवति इति भवतां भ्रान्तिरेव केवलं, तत्रापि मत्वर्थलक्षणा भवत्येव इति पूर्वपक्षिणाम् आशयः। एवं पूर्वपक्षी यद्वदति तस्य बीजं किम् इत्युक्ते वस्तुगत्या इदम् अयुक्तम्, इदं खण्डनीयमस्ति। तत्र सः किं चिन्तितवान्? धात्वर्थस्य सर्वत्र करणत्वेनैव अन्वयः इति। धात्वर्थस्य करणत्वं चेत् धात्वर्थे धातुसमीपे विद्यमानस्यापि पदार्थान्तरस्यापि करणत्वमेव वक्तव्यं, तर्हि मत्वर्थलक्षणा वक्तव्या इति स्थितिरागता। तदानीम् उच्यते एवं नास्ति नियमः इति। मा एवं गुणान्वयानुपपत्त्या हि मत्वर्थलक्षणा अङ्गीक्रियते। यदा तु भावनायां धात्वर्थस्य करणत्वेन अन्वयः तदा अन्वयानुपपत्त्या सा अङ्गीकर्तव्या। गुणविधौ च न धात्वर्थस्य करणत्वेन अन्वयः मानाभावात् इति। तत्र एकः नियमः अस्ति, उत्पत्तिविधौ कर्मणः उत्पत्तिविधिश्चेत् तत्र धात्वर्थस्य करणत्वेनैव अन्वयः इति नियमः अस्ति। उत्पत्तिविधौ इत्यपि सामान्यतः न वक्तव्यम्। वयं सामान्यतः किं चिन्तयामः? उत्पत्तिविधिः इत्युक्ते धात्वर्थस्य विधिः उत्पत्तिविधिः इति वदामः। कर्मणः विधिः उत्पत्तिविधिः, कर्मस्वरूपमात्रबोधको विधिः इत्येव लक्षणमपि कृतं। परन्तु पश्चात् नव्यग्रन्थेषु एवमपि व्यवहारः नियतः न दृश्यते। केवलं कर्मणामेव उत्पत्तिविधिः इत्यपि नास्ति। एवं तत्र यत्किञ्चित् अप्राप्तं नूतनं स्वरूपं बोध्यते तत्र उत्पत्तिविधिः इति व्यवहारः भाट्टदीपिकादिषु दृश्यते। परन्तु प्राचीनग्रन्थे तथा न दृश्यते इति भाति। लोके प्राप्तस्य बोधनं तु नास्ति, अप्राप्तस्य यत्र नूतनं स्वरूपं यदा बोध्यते तत्र उत्पत्तिः इति
उत्पत्तिः इति व्यवहारः अस्ति। एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोमसाम कृत्वा इत्यत्र रेवती वारवन्तीयसम्बन्धस्य उत्पत्तिमात्रम् एवं ग्रन्थेषु लेखनं वर्तते। रेवती वारवन्तीयसम्बन्धस्तु लोके प्राप्तो नास्ति किल, तस्य उत्पत्तिः इति व्यवहारः अस्ति। तत् स्वरूपबोधनं क्रियते। रेवती वारवन्तीयसम्बन्धः इत्युक्ते एकं कर्म नास्ति। किमर्थं वदामि इत्युक्ते नव्यग्रन्थेषु तथा स्वरूपं यदा नूतनतया बोध्यते, द्रव्यस्य स्वरूपं, दध्नः उत्पत्तिविधिः इति न भवति, यतः दधि लोके प्राप्तं, दधिस्वरूपं लोके ज्ञायते। एवञ्च लोके अज्ञातं किमपि कर्मस्वरूपं वा भवतु, अस्माकं गुरुवर्याः गणपतिभट्टमहाभागाः आचार्याः अस्याः संगोष्ठ्याः कार्यशालायाः अधुना विद्यमानायाः कक्ष्यायाः अध्यक्षत्वेन समागताः। यद्यपि तैः तत्र गन्तव्यं भवति, गत्वा पुनः गन्तव्यं अत्र अध्यक्षत्वेन आमन्त्रिताः अतः आगताः। तेभ्यः अस्मत्पक्षतः, विश्वविद्यालयपक्षतः, कार्यशालापक्षतस्य स्वागतं वाक्कुर्मः। आचार्येभ्यः प्रणामाः समर्प्यन्ते। अग्रे अनुवर्तयामि। किं वदन् आसम्, कुत्रचित् कर्म भिन्नस्यापि द्रव्यादेरपि यदा स्वरूपं नूतनतया बोध्यते तत्र उत्पत्तिविधिः इति व्यवहारः पश्चात्तनेषु ग्रन्थेषु दृश्यते। तदस्तु प्रसङ्गात् उक्तं तावदेव। एवञ्च यदा कर्मणः उत्पत्तिविधिर्भवति तत्र धात्वर्थस्य करणत्वेन अन्वयः इति कश्चन नियमस्तु वर्तते, अङ्गीकुर्मः। परन्तु सर्वत्रापि धात्वर्थस्य करणत्वेनैव भावनायाम् अन्वयः इत्यस्य नियमस्य किमपि बीजं नास्ति, तथा कोऽपि नियमो नास्ति। कुत्रचित् करणत्वेन, कुत्रचित् साध्यत्वेन, कुत्रचित् आश्रयत्वेनाप्यन्वयो भवति। अयं विषयः इदानीम् अग्रे समर्थयिष्यते। अत्रापि आश्रयत्वेन अन्वयः इत्युक्ते नूतनः कश्चन विशेषो नास्ति इत्यपि अग्रिमेषु ग्रन्थेषु लिख्यते। अत्र तु आश्रयत्वेन अन्वयः इत्येव ग्रन्थकारैः प्रयोगः कृतः। यतः आश्रयत्वं नाम कर्मत्वकरणत्वयोर्मध्ये एकं, कदाचित् करणत्वरूपम् इति कुत्रचित् लिख्यते, कर्मत्वरूपम् इति कुत्रचित् लिख्यते, द्वेधा अपि भवति। भवतु वा तृतीयप्रकारः। सर्वथापि अयं तु विषयः आदौ बुद्धौ स्थापनीयः। धात्वर्थस्य क्वचित् कर्मत्वेन, क्वचित् करणत्वेन, क्वचित् आश्रयत्वेनापि भावनायाम् अन्वयः शास्त्रे अङ्गीक्रियते इति। तस्मात् किं भवति, पूर्वपक्षिणा यदुक्तं तद् निराकृतं। पूर्वपक्षिणा उक्तमासीत् गुणविधौ अपि धात्वर्थस्य करणत्वेनैव अन्वयः, सर्वत्र करणत्वेनैव अन्वयः, विधाने वा अनुवादे वा यागः करणमिष्यते इति वार्तिकं स्वीकृत्य पूर्वपक्षिणा यदुक्तं न तद् न युज्यते इति अग्रे खण्डनं क्रियते। इदानीं मा एवं गुणान्वयानुपपत्त्या हि मत्वर्थलक्षणा स्वीक्रियते। यदा तु भावनायां त्वर्थस्य करणत्वेन अन्वयः तदा अन्वयानुपपत्त्या सा अङ्गीकर्तव्या। यतोहि यदा धात्वर्थस्य भावनायां करणत्वेन अन्वयो भवति तदानीम् उपपदार्थस्यापि करणत्वेनैव अन्वयः कर्तव्यः इति कृत्वा धात्वर्थे अभेदान्वयः अपेक्षते। तदानीं मत्वर्थलक्षणा सम्भाव्यते। मया प्रातः यद्यदुक्तं सर्वं स्मर्यते चेत् इदानीं मया उच्यमानं अवगन्तुं शक्यते, नो चेत् अवगन्तुं न शक्यते। यदा तु भावनायां धात्वर्थस्य करणत्वेन अन्वयः तदा अन्वयानुपपत्तिर्भवति। यदि उपपदस्य मत्वर्थलक्षणा न स्वीक्रियते तदानीम् अन्वयानुपपत्तिः स्यात्। अन्वयानुपपत्तिवशात् तत्र मत्वर्थलक्षणा स्वीकर्तव्या भविष्यति। परन्तु धात्वर्थस्य सर्वत्र करणत्वेनैव अन्वयः इति नियमः नास्ति किल इति खण्डयति। गुणविधौ च न धात्वर्थस्य करणत्वेन अन्वयः मानाभावात् न हि दध्ना जुहोति इत्यत्र होमस्य करणत्वं श्रूयते।
दध्ना जुहोति इत्यत्रापि होमस्य करणत्वेनैव अन्वयः कर्तव्यः इति कथं भवता निर्णीयते? यत्र होमो विधीयते तत्र करणत्वेन अन्वयः क्रियताम्। दध्ना जुहोति इत्यत्रापि होमस्य करणत्वेनैव अन्वयः कर्तव्यः इति भवता यदि समर्थनीयं, किं तत्र प्रमाणं वर्तते? दध्ना जुहोति इत्यस्ति, होमेन इति तृतीया नास्ति, जुहोति इत्यस्ति। होमस्य सम्बन्धः भावनायां प्रतीयते। सः सम्बन्धः कः स्यात् इति अस्माभिरेव चिन्तनीयमस्ति। तत्र तृतीया साक्षात् करणत्ववाचिनी तृतीया तत्र नास्ति। दध्ना इत्यत्र तृतीया अस्ति, होमेन इति तृतीया अस्ति वा? नास्ति। तर्हि होमस्य करणत्वेनैव अन्वयः इति केन प्रमाणेन निश्चीयते? साक्षात् तत्र करणत्वस्य वाचकशब्दः नास्ति। वाचकशब्दः यदा नास्ति तर्हि करणत्वं वा कर्मत्वं वा इति अस्माभिरेव स्वयं परिचिन्तनीयं। कथं परिचिन्तनीयम् इत्युक्ते एवमेव अयमेव प्राप्ताप्राप्तविवेकन्यायेन इति मया प्रातः उक्तं। सः दध्ना जुहोति इत्यत्र उच्यमानः हूधातुना उच्यमानः होमः अन्येन केनचित् प्रमाणेन प्राप्तो वा न वा इति परीक्षणीयम्। यदि न प्राप्तः तर्हि भवतु करणत्वेन अन्वयः, तर्हि अयम् उत्पत्तिविधिरेव भविष्यति। यदि मानान्तरेण प्राप्तः तर्हि तत् पुनः नास्ति। होमस्य किञ्चित् इष्टं प्रति करणत्वं वक्तुं यदि प्रमाणान्तरम् अस्ति वा? अस्ति। अग्निहोत्रं जुहोति इति तस्मिन्नेव प्रकरणे वाक्यान्तरं वर्तते। तेन वाक्येन अग्निहोत्रहोमस्य इष्टरूपफलं प्रति किञ्चित् इष्टं प्रति करणत्वम् उक्तमेव। पुनः करणत्वं वक्तव्यं नास्ति। तस्मात् किञ्चित् इष्टं प्रति करणत्वेन सः होमः वाक्यान्तरेण बोधितः। इतः परं तद् वक्तव्यं नास्ति। तस्मात् इदानीं किं कर्तव्यमस्ति? प्राप्तं तं होमम् अनूद्य तदुद्देशेन द्रव्यस्य विधानमेव कर्तव्यं। केन वाक्येन? दध्ना जुहोति इति वाक्येन। तर्हि होमस्य करणत्वं मास्तु, भावनायां करणत्वेन अन्वयो मास्तु। दध्ना होमं भावयेत्, होमेन भावयेत् इति न, होमं भावयेत्। अग्निहोत्रं जुहोति इत्यत्र अग्निहोत्र होमेन भावयेत् इति अर्थं करिष्यामः। परन्तु दध्ना जुहोति इत्यत्रापि होमेन भावयेत् इति शाब्दबोधो मास्तु, किन्तु होमं भावयेत्। होमः साध्यः, होमं सम्पादयेत्। भावयेत् इति स्थाने सम्पादयेत् इति स्थापयन्तु। तर्हि होमं सम्पादयेत् केन? दध्ना। इदानीं होमस्य करणत्वेन अन्वयो जातो वा साध्यत्वेन अन्वयो जातो वा? साध्यत्वेनैव अन्वयः जातः। तथैव वक्तव्यं। किमर्थं? होमस्य पूर्वमेव प्राप्तत्वात्। तदेव उच्यते न हि दध्ना जुहोति इत्यत्र होमस्य करणत्वं श्रूयते न श्रूयते। तद्वाचकतृतीयाद्यभावात्। कल्प्यते इति चेत् कल्पयामः खलु वयम् इति कश्चित् पृच्छेत्। यतः सोमेन यजेता इत्यत्रापि भवान् वादं करोति यागस्य करणत्वेन अन्वयः कर्तव्यः इति। किं तत्र करणत्ववाचक तृतीया श्रूयते वा? नास्ति। भवता कल्प्यते। तद्वद् अत्रापि वयं कल्पयामः इत्युक्ते कल्पयामः कदा? कल्पकम् अस्ति चेत् कल्पयामः। कल्पयितुमपि प्रमाणमपेक्षते। यथा कथञ्चित् कल्पयितुं शक्यते वा इति। कल्प्यते इति चेत् न, गुणस्य तत्र विधित्सितत्वेन साध्याकाङ्क्षायां साध्यत्वकल्पनायाः एव उचितत्वात्। दध्ना जुहोति इत्यत्र विधित्सितम् इत्येकं पदं। विधित्सितम् इत्युक्ते विधातुम् इष्टं। विधित्सितं विधातुम् इष्टं। किं तत्र विधातुम् इष्टम् इत्युक्ते कस्य विधानाय इदं वाक्यम् आगतं? दध्नः विधानाय, न तु होमस्य विधानाय। कुतः? होमस्य विधानम् अग्निहोत्रं जुहोति इति वाक्येन कृतं। पुनः तत् न विधातव्यं। विहितस्य विधानं व्यर्थम्। अतः अत्र होमस्य विधानं न क्रियते, कर्तुं न इष्टं। होमस्य विधानमेव अत्र क्रियते इत्यत्र तात्पर्यग्राहकं नास्ति, कल्पकं नास्ति। अतः उच्यते गुणस्य तत्र विधित्सितत्वेन, गुणस्य इत्युक्ते अङ्गस्य दध्नः तत्र विधित्सितत्वेन साध्याकाङ्क्षायाम्। इतः परं का आकाङ्क्षा अस्ति इत्युक्ते गुणः करणत्वेन, गुणेन दध्ना
दध्ना किं भावयेत् इत्येव साध्याकाङ्क्षा एव अस्ति। विधित्सितं किं गुणः दधि विधित्सितं दध्नः करणत्वेन विधानं वर्तते तत्र सन्देहो नास्ति। किमर्थं दध्ना इति तृतीया श्रूयते दध्ना इति तृतीया श्रूयते तदानीं दध्नः करणत्वं वा साध्यत्वं वा इति सन्देहः एव नास्ति। तर्हि दध्ना किं किं भावयेत् इति अस्माकं साध्याकाङ्क्षा एव अवशिष्यते। तस्यां साध्याकाङ्क्षायां होमस्य साध्यत्वमेव कल्पनीयं न तु करणत्वम् इति वदति। गुणस्य तत्र विधित्सितत्वेन साध्याकाङ्क्षायां साध्यत्वकल्पनायाः एव उचितत्वात् दध्ना होमं भावयेत् इति दध्ना होमं सम्पादयेत् दध्ना होमं निर्वर्तयेत् इत्येवं तस्य व्याख्यानं कर्तुं शक्यते इति तत्र प्रकृते अपेक्षितः विषयः उक्तः। एवञ्च एतेन किं निर्णीतम् इत्युक्ते इदानीं सिद्धान्तं प्रति आगतं पुनः कथमागतं गुणविधौ मत्वर्थलक्षणा न भवति भयं मास्तु गुणविधौ मत्वर्थलक्षणा न भवति इत्यागतम्। इतः परं प्रासङ्गिकविचारः क्रियते। न च अयमस्ति नियमः भावनायां धात्वर्थस्य करणत्वेनैव अन्वयः न प्रकारान्तरेण इति। तत्र कानिचित् प्रमाणानि उच्यन्ते। भावनायां धात्वर्थस्य अन्वयः कर्तव्यः। यदा चिन्तयामः तदानीम् एकैकेन पदेन कः कः अर्थः उपस्थाप्यते इति द्रष्टव्यं। तस्मिन् तस्मिन् अर्थे अन्वयः कर्तव्यः। इदानीं भावना वर्तते। भावना कस्य अर्थः आख्यातस्य अर्थः यजेत जुहुयात् आख्यातप्रत्ययेन भावना उच्यते। तस्यां भावनायां धात्वर्थस्य अन्वयः कर्तव्यः। यजेत इत्यत्र अंशद्वयमस्ति। तत्प्रत्ययः धातुः एतत् सर्वं बहुवारं पठितं। तर्हि धात्वर्थस्य भावनायाम् अन्वयः कर्तव्यः। केन सम्बन्धेन अन्वयः इत्युक्ते मया पूर्वमेव उक्तं भाटरहस्यादिषु लिख्यते कर्मत्वकरणत्व अन्यतरसम्बन्धेन धात्वर्थस्य भावनायाम् अन्वयः इति लिख्यते। तदेव अत्रापि उच्यते। कर्मत्वेन करणत्वेन इतोपि अपेक्षते चेत् आश्रयत्वेनापि अन्वयो भवति। भवता यदुक्तं तद् असमीचीनं। भवता किमुक्तं धात्वर्थस्य करणत्वेनैव भावनायाम् अन्वयो भवति इति भवता उक्तं। तथा नियमः अस्ति वा नास्त्येव। तथा नियमः कथम् एवं ज्ञायते एवं नियमो नास्ति इति कथं ज्ञायते इत्यत्र प्रमाणानि वदति। न चायमस्ति नियमः भावनायां धात्वर्थस्य करणत्वेनैव अन्वयः न प्रकारान्तरेण इति षष्ठाद्यपूर्वपक्षानुत्थानापत्तेः। किं लिख्यते षष्ठाद्यपूर्वपक्ष अनुत्थानापत्तेः। षष्ठाद्यपूर्वपक्षः तत् किं षष्ठाद्यपूर्वपक्षः षष्ठाध्याये आद्याधिकरणे यः पूर्वपक्षः सः षष्ठाद्यपूर्वपक्षः। षष्ठाध्यायो नाम कुत्रत्यः षष्ठाध्यायः जैमिनीये द्वादशलक्षण्यां षष्ठः अध्यायः भवति किल। तत्र अधिकरणानि भवन्ति। तत्र आद्यम् अधिकरणं किं तदधिकरणं ज्ञायते वा स्वर्गकामाधिकरणम् इत्युच्यते। तस्मिन्नेव अधिकरणे स्वर्गकामो यजेत इति वाक्यस्य अर्थः विचारितः। तस्मिन् अधिकरणे यः पूर्वपक्षः कृतः सः पूर्वपक्षः न उत्तिष्ठेत्। यदि भवता यदुक्तं तत् समीचीनं स्यात् तर्हि षष्ठाध्याये आद्याधिकरणे स्वर्गकामाधिकरणे यः पूर्वपक्षः कृतः सः पूर्वपक्षः तस्य पूर्वपक्षस्य अवकाशः एव न स्यात् इति। कथम् इत्युक्ते तत्र विचित्रमस्ति। षष्ठाध्याये स्वर्गकामो यजेत इत्यत्र एकः पूर्वपक्षः प्रदर्शितः। कथं तत्र सन्देहः आसीत्। याग इत्युक्ते प्रथमतः भाव्याकाङ्क्षा भवति भोः। यदा किं भावयेत् केन भावयेत् कथं भावयेत् इति आकाङ्क्षात्रयमस्ति किल। तत्र प्रथमतः का आकाङ्क्षा भाव्याकाङ्क्षा साध्याकाङ्क्षा भवति। साध्याकाङ्क्षायाम् उत्पन्नायां साध्यत्वेन कस्य अन्वयः इति प्रथमतः वक्तव्यम्। अनन्तरमेव अन्यस्य अन्वयः चिन्तनीयः। एवमेव क्रमः साध्याकाङ्क्षा करणाकाङ्क्षा इति कर्तव्यताकाङ्क्षा। तत्र पूर्वपक्षिणा एवम् उक्तं स्वर्गकामो यजेत इत्यत्र प्रथमतः जायमाना आकाङ्क्षा साध्याकाङ्क्षा किल। साध्याकाङ्क्षायां यागस्यैव साध्यत्वेन अन्वयो भवतु। यागस्यैव साध्यत्वेन अन्वयो भवतु।
तर्हि स्वर्गकामः इति पदं किं करोति इत्युक्ते तस्य करणत्वेन अन्वयो भवतु स्वर्गकामपदार्थस्य। स्वर्गकामपदस्य अर्थः स्वर्गविषयककामनावान् इति वा भवतु अथवा लक्षणया स्वर्गः इत्येव भवतु। स्वर्गशब्दस्य अन्यं कञ्चन अर्थं कल्पयिष्यामः इत्यादिकं पूर्वपक्षिणा उक्तम्। यं कञ्चन अन्यम् अर्थं प्रकल्प्य यागं भावयेत् इत्यन्वयः क्रियताम् इति पूर्वपक्षिणा प्रश्नः कृतः। तस्य निराकरणं कृत्वा तथा नास्ति, तत्र यागस्य करणत्वेनैव अन्वयः स्वर्गस्य भाव्यत्वेन अन्वयः कर्तव्यः इति निर्णयश्च कृतः। स्वर्गकामपदस्य स्वर्गे लक्षणा स्वीकर्तव्या, एवञ्च लक्षितस्य स्वर्गस्य साध्यत्वेन अन्वयः कर्तव्यः। तस्यैव इष्टत्वात् स एव खलु इष्टः। यागस्तु न इष्टः। यागः कदा इष्टो भवति? यागः स्वर्गस्य साधनं चेत् यः स्वर्गम् इच्छति तस्य यागे इच्छा भवति, न तु साक्षात्। स्वर्गस्य तु सुखरूपत्वेन तत्र स्वरसतः इच्छा भवति। तस्मात् इष्टस्य साक्षात् उपस्थितिः यदा भवति तदा इष्टस्य फलस्य उपस्थितिः यदा भवति तदा तस्यैव भाव्यत्वेन अन्वयः कर्तव्यः इति निर्णयं कृत्वा पूर्वपक्षी खण्डितः। भवतु पूर्वपक्षी केनापि खण्डनं क्रियतां, पूर्वपक्षः कः कृतः इति पश्यतु, तदेव अत्र अपेक्षते अस्माकं। पूर्वपक्षिणा उक्तं यागस्य तत्र साध्यत्वेन अन्वयो भवतु इति पूर्वपक्षिणा उक्तम्। यागस्य साध्यत्वेन अन्वयो भवतु इति पूर्वपक्षिणा उक्तम्। पश्यन्तु, यदि सर्वत्र वाक्येषु धात्वर्थस्य करणत्वेनैव अन्वयः इति कश्चन शास्त्रे नियमः स्यात् तर्हि अस्मिन् अधिकरणे पूर्वपक्षस्य सम्भावना एव नास्ति। यदा नियमः अस्ति किल, करणत्वेनैव अन्वयः इति नियमम् उल्लङ्घ्य कोऽपि सम्भावनामेव न कुर्यात्। परन्तु साध्यत्वेन अन्वयो भवतु इति पूर्वपक्षः यतः दृश्यते अतः अस्माभिः इदं ज्ञायते कदाचित् साध्यत्वेनापि अन्वयः सम्भाव्यते इति। यद्यपि तत्र न सम्भवति परन्तु कुत्रचित् सम्भाव्यते चेदेव खलु। एवमस्ति शास्त्रेषु सामान्यतः नियमः, कुत्रापि यद् न सम्भाव्यते तद् न आपादयितुं शक्यते। कुत्रचित् तत् प्रसिद्धं स्यात् चेदेव अत्रापि एवं भवतु इति आपादनं सम्भवति। यत् कुत्रापि न प्रसिद्धं तद् आपादयितुं शक्यते वा? न शक्यते। एवम् आपत्तिरपि यदा आपत्तिः खण्ड्यते अस्माभिः, प्रश्नः पूर्वपक्षः निराक्रियते, परन्तु पूर्वपक्षोऽपि कुत्रचित् तद्वत् सम्भाव्यते चेदेव सः कर्तुं शक्यते, अन्यथा न कर्तव्यः। अत्र स्वर्गकामाधिकरणे धात्वर्थस्य साध्यत्वेन अन्वयः भवतु इति पूर्वपक्षिणा उक्तम् इत्यनेन अस्माभिः किं ज्ञायते? साध्यत्वेनापि धात्वर्थस्य अन्वयः न अत्यन्तम् असम्भावितः किन्तु सम्भावित एव इत्यवगम्यते। तस्मात् किमर्थम् इदम् उक्तम् इत्युक्ते अतः धात्वर्थस्य करणत्वेनैव अन्वयः इति अस्मिन् शास्त्रे नियमो नास्ति इति अनेन अवगम्यते। इदानीं मया यदुक्तं तदा अयं ग्रन्थकारः स्वयमेव स्पष्टं विवृणोति। षष्ठाध्येहि यजेत स्वर्गकामः इत्यादौ प्रत्ययवाच्यायां वक्ष्यमाण अर्थभावनायां समानपदश्रुत्या यागस्य भाव्यत्वम् आशङ्क्य अपरुषार्थत्वेन परिहृतम् इति। स्पष्टतया विवरणं लब्धं वा? अस्माकम् इदं स्पष्टतया विवरणं। स्वर्गकामो यजेत इत्यादौ प्रत्ययवाच्यायां वक्ष्यमाण अर्थभावनायां, तत्र अस्मिन् ग्रन्थे शाब्दीभावना इति द्वयं वर्तते खलु। आर्थीभावनाविषये निरूपणम् अन्ते वर्तते। वयम् अर्थसङ्ग्रहं पठामश्चेत् तथा न, अर्थसङ्ग्रहकारैः कारुण्येन आरम्भे एव भावनाद्वयमपि प्रतिपादितं। भावना द्विविधा वर्तते, शाब्दीभावना आर्थिभावना, तत्र भाव्यत्वेन आकाङ्क्षात्रयमस्ति, सर्वम् आरम्भे उक्तम्। एषः ग्रन्थकारः किं कृतवान् इत्युक्ते अस्य ग्रन्थस्य क्रमः अन्यः। अनेनापि ग्रन्थकारेण भावनाद्वयम् अस्ति इत्युक्तं, परन्तु आर्थिभावनाविषये निरूपणं तु अन्ते कृतं। यतः विधिनिरूपणमेव तावत्पर्यन्तं। विधिः नाम शाब्दीभावना, अत एव आर्थिभावना वक्ष्यमाणा वर्तते अन्ते। अतः वक्ष्यमाणा अर्थभावनायां सा कीदृशी वर्तते? प्रत्ययवाच्या, प्रत्ययेन उच्यते। तत्प्रत्ययेन आख्यातप्रत्ययेन उच्यते आर्थीभावना। अतः प्रत्ययवाच्यायां वक्ष्यमाण अर्थभावनायाम् इत्युक्तम्। अर्थभावनायामेव अन्वयः कर्तव्यः, कस्य? धात्वर्थस्य।
तर्हि कस्य अन्वयो भवतु इत्युक्ते समानपदश्रुत्या यागस्य भाव्यत्वम् आशङ्क्य। यागः यागस्य अन्वयः कर्तव्यः। किं तत्र प्रमाणम् इत्युक्ते समानपदश्रुतिः। समानपदश्रुतिः इत्युक्ते एकेन पदेनैव द्वयं बोध्यते। एकं पदं यजेत इति पदं, तत्र अंशद्वयं यजि धातुः तप्रत्ययश्च। तत्र तप्रत्ययेन भावना बोध्यते, यजधातुना यागः बोध्यते। एवञ्च यागः भावना इत्येतद्वयम् एकेन पदेन नाम तिङन्तेन, एकेन तिङन्तपदेन द्वाभ्याम् अंशाभ्यां बोध्यते खलु। एवञ्च अयं नियमः मया आरम्भे एव उक्तः। एकस्मिन् पदार्थे अपरस्य कस्यचित् पदार्थस्य अन्वयः कर्तव्यश्चेत् पदान्तरस्य अर्थस्य अन्वयः कर्तव्यो वा तस्यैव पदस्य अपरांशे उच्यमानः अर्थः अन्वयतव्यो वा इत्युक्ते अत्यन्तं सन्निकृष्टं यदस्ति एवं सन्निकृष्टस्य सम्बन्धः कर्तुं शक्यते चेत् सन्निकृष्टतमस्य यदा सम्बन्धः कर्तुं शक्यते तदा तदेव कर्तव्यं। तद् न सम्भवति चेदेव अन्यत् पर्यालोचनीयम्। इदानीं यजेत इत्यस्ति, यजेत इति श्रुतं। ता इति प्रत्ययस्य अर्थः भावना, अर्थभावना। तत्र साध्याकाङ्क्षा जाता। किं भावयेत् इति। साध्याकाङ्क्षायां कस्य अन्वयः कर्तव्यः इत्युक्ते समीपे उच्चरितस्य अन्यस्य कस्यचित् पदस्य अर्थः योजनीयो वा अथवा तस्यैव पदस्य यः प्रकृत्यंशः तस्य अर्थः योजनीयो वा इति विचार्यमाणे तस्यैव पदस्य यः प्रकृत्यंशः वर्तते यजि धातुः तदर्थः यागः तस्यैव अन्वयः सम्भवति चेत् तदेव कर्तव्यं। सम्भवति वा न वा इति परीक्षणीयं। सम्भवति। यतः यागः भाव्य एव न भवति वा। भाव्यः नाम किं? निष्पाद्यः। यागः निष्पाद्यः अस्ति किल। यागः निष्पाद्यः अस्ति। केनचित् द्रव्येण यागः निष्पाद्यते। तस्मात् यागे भाव्यत्वम् अप्रसिद्धम् इति न। तस्मात् यागस्य भाव्याकाङ्क्षायां समानपदश्रुत्या समानपदेन बोध्यत्वात् समानपदबोध्यमानत्वात् तदेव प्रमाणं कृत्वा यागस्य भाव्यत्वमेव अस्तु इति पूर्वपक्षिणा आशङ्का कृता। आशङ्का नाम पूर्वपक्षः कृतः इत्यर्थः। सिद्धान्तिना किं कृतम्? अपुरुषार्थत्वेन परिहृतम् इति। यागस्य पुरुषार्थत्वं नास्ति, तस्मात् तस्य भाव्यत्वेन अन्वयो न कर्तव्यः इति पूर्वपक्षिणा सिद्धान्तिना उक्तम्। यागस्य पुरुषार्थत्वं नास्ति वा? धर्मः पुरुषार्थः इति उच्यते। यागः धर्मः, सः पुरुषार्थो न भवति इति कथम् इत्युक्ते पुरुषार्थो नाम कः? पुरुषेण अर्थ्यमानः पुरुषार्थः। अस्माभिः काम्यमानः खलु पुरुषार्थो भवति। यागः न काम्यते वा इत्युक्ते न काम्यते भोः। कदा काम्यते? यागः अस्माकस्य फलस्य जनकश्चेत् काम्यते। स्वरूपेण तन्न काम्यते। यागः इत्येव यागः काम्यते इति नास्ति। तदा अस्माकम् इष्टं फलं प्रयच्छति इति कृत्वा काम्यते। भवता इदानीं स्वर्गस्य भाव्यत्वेन अन्वयम् अनुत्वा याग एव भाव्यत्वेन अन्वयतु इत्युक्ते यागस्य इदानीं स्वर्गसाधनत्वं नास्ति। यदि अत्र यागस्यैव भाव्यत्वेन अन्वयः स्यात् तर्हि का स्थितिर्भविष्यति? यागस्य स्वर्गसाधनत्वं त्वे किमपि प्रमाणं नास्ति इति भविष्यति। स्वर्गकामो यजेत इति वाक्ये यदि यागस्यैव भाव्यत्वेन अन्वयः स्यात् तर्हि सः यागः स्वर्गस्य साधनम् इत्यत्र किमपि प्रमाणं नास्ति। यतः प्रमाणम् अस्ति चेत् इदमेव प्रमाणं वक्तव्यम्। अस्य वाक्यस्य भवता अन्यथा अन्वयः क्रियते तर्हि सः यागः स्वर्गजनको न भवति। स्वर्गजनकः इत्यत्र प्रमाणं नास्ति। एवञ्च स्वर्गजनकत्वं यागे यावत्पर्यन्तम् अस्माभिः न ज्ञायते तावत्पर्यन्तं सः पुरुषार्थो न भवति। तस्मात् अपुरुषार्थत्वेन तस्य भाव्यत्वेन अन्वयः कर्तुं न शक्यते इति। यदि च धात्वर्थस्य करणत्वेनैव भावनायाम् अन्वयः अदा भाव्यत्वशङ्का एव न उदेति इति व्यर्थं षष्ठाद्यम् अधिकरणम् आपद्येत इति। अधिकरणम् इत्यस्ति किल। अधिकरणं कदा सार्थकं भवति? अधिकरणे किं भवति? कश्चन विषयः किञ्चित् विषयं तत्र एका शङ्का एवमर्थो वा इति शङ्का, तत्र कश्चन पूर्वपक्षः, तस्य खण्डनम्, एतत् सर्वम् अपेक्षते। एकम् अधिकरणं कदा सार्थकं भवति इत्युक्ते तस्मिन् अधिकरणे क्रियमाणः पूर्वपक्षः किञ्चित् सम्भाव्यते चेत्, रेलेवेन्त् इत्युच्यते खलु, तस्य किञ्चित् रेलेवेन्स् एव नास्ति इति मन्यतां, तर्हि तद् किमर्थं खण्डनीयं?
सः पूर्वपक्षः प्रष्टुमेव अशक्यः इति यदि स्थितिरस्ति तर्हि तस्य निराकरणार्थम् एकम् अधिकरणम् आरब्धम् इत्युक्ते व्यर्थमेव तदधिकरणं स्यात्। परन्तु व्यर्थमिति न वक्तव्यं। तस्मात् तस्य पूर्वपक्षस्य सार्थक्यमपेक्षते। तदर्थं किं वक्तव्यम् इत्युक्ते भाव्यत्वेन अन्वयो भवतु इति पूर्वपक्षिणा यदुक्तं तद् अत्यन्तम् अयुक्तम् इति न। यद्यपि सिद्धान्तिनाम् अभिप्रायः श्रूयते तदानीं तद् अयुक्तं भविष्यति। परन्तु तावत्पर्यन्तं तद् युक्तमेव। अनेन किं ज्ञायते इत्युक्ते धात्वर्थस्य भाव्यत्वेनापि अन्वयः सम्भाव्यते इति ज्ञायते। अग्रे किञ्च वाजपेयाधिकरणे तन्त्रसम्बन्धः आशङ्क्यपरिहृतः इति इदमपि तत्र प्रमाणं भवति। कुत्र प्रमाणं? धात्वर्थस्य करणत्वेनाप्यन्वयः साध्यत्वेनाप्यन्वयः सन्ति। अत्र आचार्यैः अकाडेमिक् कौन्सिल् मीटिङ्ग् तत्र प्रचलति। तदर्थं गन्तव्यं भवति। मयापि गन्तव्यं भवति, परन्तु कुलसचिवानां सविधे अहम् उक्त्वा आगतवान्। अत्र मया किमपि न क्रियते अत्र, परन्तु कार्यशाला अस्माभिः आयोज्यते, अतः मया गन्तव्यम् इत्युक्त्वा अत्र अहम् आगतः। अतः एतैः अवश्यं तत्र गन्तव्यम्। यतः वरिष्ठ आचार्याः भवन्ति, अतः एतैः अधुना सम्माननं क्रियते। विशेषः अस्ति। नाम अधुना 22 जनवरी मासे अयोध्या सरयुवाः तीरे श्रीराममन्दिर कुम्भाभिषेकः सम्प्रोक्षणं भविष्यति। तत्र इमे आचार्याः अस्माकं प्रधानमन्त्रिणा नरेन्द्र दामोदर मोदी तैः एते तावत् आहूताः भवन्ति। तदर्थम् एते तत्र गमिष्यन्ति। ह्यः एते स्वयम् उक्तवन्तः मण्णिगडे, अद्य अस्माकं कुलपतिवर्यैः एवं कुलसङ्कायप्रमुखैः एवं कुलसचिवैः सर्वैरपि मिलित्वा तत्र सम्माननं कृतम्। अस्माकं तु वयं मीमांसकाः, तन्त्रेण सर्वं क्रियते। तन्त्राध्यायः अस्माभिः अङ्गीकृतः खलु। एकेनैव कार्येण द्वयोः सम्पत्तिः भवति। अतः तदर्थमपि अत्र सम्माननीयाः इमे आचार्याः। आचार्य निमेषद्वयं किमपि उद्बोधनं कार्यं श्रोतॄणां कृते। अस्माकम् उद्बोधनं मास्तु, वयं ये वक्तिताः। मीमांसाशास्त्रे न्यायप्रकाशे काचन विशिष्टा व्याख्यानमाला एवं कार्यशाला आयोजिता वर्तते। मीमांसा विभागस्य धन्यवादाः समर्प्यन्ते। विषयाः एतेषां पुरतः मया उच्यन्ते चेत् आभासः एव भवति। अहम् एकं स्मरामि, तत् अहं सूचयितुम् इच्छामि। मीमांसा न्यायप्रकाश परीक्षालेखनानन्तरं कानिचित् पत्राणि मन्निकटे बहोः कालात् पूर्वं मूल्याङ्कनाय समागतानि आसन्। तत्र यजेतः स्वर्गकामः इत्यत्र अर्थः कथं वर्णनीयः इति प्रश्नः पृष्टः आसीत्। एकेन विद्यार्थिना लिखितमासीत्, स्वर्गकामं यजेत इति। यः स्वर्गं कामयते तं यजेत इत्यर्थः इति ब्राकेट् मध्ये स्थापितमासीत् तेन।
इदानीमपि स्मर्यते। यदि अहं मीमांसायां वदामि तादृशी एव मदीया स्थितिः भवेत्। अतः इयं विशिष्टा काचन व्याख्यानमाला, तत्रापि मीमांसाशास्त्रेषु मूर्धन्याः अस्माकं देवनाथाचार्याणां शिष्याः एवं मणिद्राविडशास्त्रिणां च शिष्याः अत्र समागत्य कक्षां चालयन्ति इति अत्यन्तं सन्तोषस्य विषयः। भवन्तः सर्वेपि एतादृशम् अवकाशं स्वीकृत्य ज्ञानिनः भवन्तु इति आशासे कार्यान्तरमस्ति, अहं गच्छामि। सर्वेभ्यः धन्यवादाः। विशिष्य अस्माकं नारायणमहाभागाः मां प्रीत्या आह्वयन्ति तदा तदा एवं सन्मानयन्ति। अतः सन्मानस्वीकरणार्थम् आहुताः इति कृत्वा तेभ्यः पुनः कार्तज्ञपुरस्सरं धन्यवादं समर्पयामि। विरमामि। धन्यवादाः आचार्याः। समयः न्यूनः इति भाति, यतः चतुर्वादने समापनीयमिति वदन्ति। अत्र कार्यक्रमः कश्चन अस्ति इत्यपि। वाजपेयाधिकरणम् इति एकम् अधिकरणम् अस्ति। तत्र वाजपेयेन स्वाराज्यकामो यजेत इत्येकं वाक्यम् आदाय विचारः कृतः। तत्र पूर्वपक्षिणा उक्तं वाजपेयं नाम किम् इति उच्यतामिति। एकं द्रव्यम् इत्युक्तं पूर्वपक्षिणा। वस्तुगत्या किमस्ति, वाजपेयपदं नामधेयं। वाजपेयपदं नामधेयं भवति सिद्धान्ते। पूर्वपक्षे किमस्ति इत्युक्ते किमपि द्रव्यं यवागुः वा किमपि द्रव्यं वाजपेयशब्देन उच्यते, तदेव तत्र विधीयते इति उक्तं। वाजपेयेन स्वाराज्यकामो यजेत इत्यत्र। तर्हि किं भवति, द्रव्यमपि अनेन विधीयते, फलसम्बन्धोऽपि विधीयते इति स्थितिः। तदानीं एकस्मिन्नेव वाक्ये धात्वर्थेन सह द्वयोः सम्बन्धः वक्तव्यः। धात्वर्थः भवति यागः, वाजपेये यागः, तस्य फलं भवति स्वाराज्यं। स्वाराज्यं नाम स्वर्गविशेषः, मोक्षो न। स्वाराज्यं नाम स्वर्गविशेषः। स्वर्गस्य बहूनि नामानि वर्तन्ते। स्वर्गोऽपि बहुविधः अस्ति, एकविधः इति न चिन्तयन्तु। स्वर्गविषये अनन्तरं वक्तव्यं, पृथक् वक्तव्यम्। इदानीं स्वाराज्यरूपस्य फलस्य अपि सम्बन्धः अत्र उच्यते। वाजपेयं नाम किमपि द्रव्यम् इति भवतां मतं चेत् द्रव्यस्य अपि सम्बन्धः उच्यते। तर्हि द्रव्यस्य धात्वर्थेन सम्बन्धः, फलस्यापि सम्बन्धः। इदं पूर्वोक्तवदेव भविष्यति। विरुद्धत्रिकद्वयकल्पना, विरुद्धत्रिकद्वय आपत्तिः इति यद् उक्तं तद् अत्रैव विचारितम्। अस्मिन्नेव अधिकरणे सः विषयः वस्तुगत्या वर्तते। अयं विषयः पूर्वमेव उक्तः। तदानीं पूर्वपक्षिणा एवं प्रश्नः कृतः, एकस्यैव धात्वर्थस्य फलेन सह द्रव्येण सह कथं सम्बन्धो भवति इति पृष्टे पूर्वपक्षिणा उक्तं युगपदेव सम्बन्धः भवतु इति पृष्टम्। तन्त्रसम्बन्धः, इदानीम् आचार्यैः उक्तं खलु तन्त्रम् इति। वयं तन्त्रेण कुर्मः इति। तन्त्रेण कुर्मः इत्युक्ते युगपत् कुर्मः इत्यर्थः। तन्त्रेण युगपत्। तर्हि एकस्मिन्नेव धात्वर्थे युगपदेव फलस्यापि सम्बन्धः बुध्यते, फलं प्रति करणत्वमपि बुध्यते, द्रव्यं प्रति साध्यत्वमपि बुध्यते। वाजपेयो नाम किञ्चित् द्रव्यं, तत् प्रति साध्यत्वमपि बुध्यते, फलं प्रति करणत्वमपि बुध्यते। इत्येवम् एकस्मिन्नेव धात्वर्थे युगपत् करणत्वरूपेण सम्बन्धः, एकस्य अन्यस्य साध्यत्वेन रूपेण सम्बन्धः इत्येवं द्वयोः युगपत् सम्बन्धः तन्त्रसम्बन्धः अस्तु। तथा च धात्वर्थस्य भावनायां युगपत् कर्मत्वेन करणत्वेन इति, कर्मत्वेन नाम साध्यत्वेन, साध्यत्वेन करणत्वेन च अन्वयः भवतु। फलं प्रति करणत्वेन, द्रव्यं प्रति साध्यत्वेन, करणत्व साध्यत्वाभ्यां युगपत् अन्वयो भवतु इति प्रश्नं कृत्वा
सिद्धान्तिना किमुक्तम् एवं न भवति विरुद्धत्रिकद्वयापत्तिर्भवति इदं प्राथमिकम् उक्तम् इत्युक्त्वा पूर्वपक्षी खण्डितः अस्माकं प्रकृते अपेक्षितांशः कः इत्युक्ते पूर्वपक्षिणा आशङ्का कृता किल का आशङ्का कृता एकस्यैव धात्वर्थस्य कारणत्वेन साध्यत्वेन च युगपत् भावनायाम् अन्वयः अस्तु इति पूर्वपक्षः कृतः अनेन किं ज्ञायते धात्वर्थस्य भावनायां साध्यत्वेनापि अन्वयः सम्भाव्यते इति ज्ञायते तदेव अस्माकम् अपेक्षते एवञ्च अनेनापि वाजपेयाधिकरण पूर्वपक्षं दृष्ट्वापि वयम् इदम् अवगच्छामः यत् धात्वर्थस्य भावनायां करणत्वेनैव अन्वयः इति अस्मिन् शास्त्रे नियमो नास्ति इति अवगच्छामः तदेव उक्तं किञ्च वाजपेयाधिकरणे तन्त्रसम्बन्धः आशङ्क्य परिहृतः धात्वर्थस्य करणत्वेन एव अन्वये तन्त्रसम्बन्धशङ्का एव न स्यात् तन्त्रसम्बन्धशङ्का परिहारौ च तत्र व्याख्यातौ तन्त्रसम्बन्धः वस्तुगत्या सिद्धान्तिना अङ्गीकृतः इति न परन्तु पूर्वपक्षिणा पृष्टः एतेन पश्यन्तु पूर्वपक्षिणां प्रश्नोऽपि अस्माकं किञ्चित् मार्गदर्शकः अस्ति सिद्धान्त एव अस्माभिः श्रोतव्यः इति न पूर्वपक्षोऽपि श्रोतव्यः पूर्वपक्षं श्रुत्वा एव सिद्धान्तः श्रोतव्यः पूर्वपक्षस्य रीतिरपि अस्माकं बहुविधान् उपदेशान् करोति किञ्च धात्वर्थस्य न करणत्वेनैव अन्वयः गुणकामाधिकरणे आश्रयत्वेन धात्वर्थान्वयस्य उक्तत्वात् अयं तृतीयः विषयः इत्युक्ते इदमेव प्रमेयं साधयितुं पुनः युक्त्यन्तरमुच्यते किञ्च किञ्च इति यदा दृश्यते शास्त्रेषु ग्रन्थेषु युक्त्यन्तरमुच्यते किञ्च इति यदा दृश्यते तदा युक्त्यन्तरं पूर्वस्मिन् उक्ते विषये पुनः युक्त्यन्तरं प्रदर्शयति इति व्याख्याकाराः लिखन्ति धात्वर्थस्य आश्रयत्वेन अन्वयः इत्यपि एका रीतिरस्ति इदं दध्नेन्द्रियकामस्य जुहुयात् इत्यादि वाक्यस्य विचारसन्दर्भे एवं दृश्यते फलाय गुणविधिः इत्येकः प्रकारः फलाय गुणविधिः इत्येकः प्रकारः अत्र वर्तते अत्र अनेके विधिप्रकाराः उच्यन्ते इदानीं द्वयं भवद्भिः इदानीमेव ज्ञातम् अत्र उत्पत्तिविधिः न विशिष्टविधिः गुणविधिः गुणविधिः विशिष्टविधिः इत्येकः विभागः उत्पत्तिविधिः अधिकारविधिः विनियोगविधिः प्रयोगविधिः इत्येकः विभागः अपूर्वविधिः नियमविधिः परिसंख्याविधिः इत्येकः विभागः इतोपि भाटदीपिकादिषु पश्यामश्चेत् षोडा विधिप्रकाराः इति वर्तन्ते षड् विधिप्रकाराः शुद्धधात्वर्थकरणकभावनाविधिः अन्योद्देशेन शुद्धधात्वर्थकरणकभावनाविधिः इत्यादि तद् पश्चात् पठनीयम् इत्येवं विधेः अनेके विभागाः वर्तन्ते शास्त्रे तत्र अनेकेषु विभागेषु मध्ये अयम् एकः विभागः फलाय गुणविधिः इति दध्ना जुहोति इत्यत्र फलाय गुणविधिः नास्ति धात्वर्थोद्देशेन गुणविधिः धात्वर्थः तस्य फलं फलम् इति नोच्यते फलम् इति शब्देन कदा व्यवहारः इत्युक्ते यदस्माकं पुरुषार्थत्वेन प्राप्तं साक्षात् पुरुषार्थत्वेन यत् प्राप्यते तदेव फलम् होमस्तु साक्षात् पुरुषार्थत्वेन न प्राप्यते तत् पुरुषार्थं प्रति साधनत्वात् पुरुषार्थ इति व्यवह्रियते दध्ना इन्द्रियकामस्य जुहुयात् इत्येकं वाक्यम् अनेन वाक्येन इन्द्रियम् उद्दिश्य दधि करणत्वेन विधीयते तत्र धात्वर्थः आश्रयत्वेन सम्बध्यते इत्येकः व्यवहारः अस्ति तं विषयम् उक्त्वा प्रायेण मम समयः समाप्यते इति भाति तमपि विषयं विस्तरेण वक्तुम् अवकाशो न स्यात् परन्तु अहं संक्षेपेण वदामि एवं स्थितिः अस्ति अग्निहोत्रप्रकरणे अग्निहोत्रं जुहोति इति अग्निहोत्रहोमस्य उत्पत्तिविधिरस्ति इति वयं जानीमः अनन्तरं किमस्ति अग्निहोत्रं जुहुयात् स्वर्गकामः इति तस्य स्वर्गरूपफलसम्बन्धः एकेन वाक्येन बोध्यते यावज्जीवम् अग्निहोत्रं जुहोति इत्येकं वाक्यमस्ति तत् नित्याग्निहोत्रं तस्य नित्यत्वं बोधयति एवं तत्र एकैकस्य वाक्यस्य एकैकं कार्यं वर्तते एकस्मिन्नेव प्रकरणे बहूनि तत्सम्बद्धानि वाक्यानि भवन्ति तस्य एकैकस्य कृत्यं भिन्नं भिन्नं भवति तत् विभज्य दीयते कार्यं यदा बहवः कार्यकर्तारः भवन्ति अस्माभिः अस्य इदं कार्यम् अस्य इदं कार्यम् इति विभज्य दीयते किल तद्वत् यदा शास्त्रतात्पर्यं चिन्तयामः
तदानीम् एकस्मिन् प्रकरणे विद्यमानानि वाक्यानि स्वीकृत्य तत्र एकैकस्य वाक्यस्य बोध्यम् इदमेव शास्त्रकारैः निर्णयः क्रियते। तदानीं तं निर्णयम् आदाय मया इदमुक्तम्। अग्निहोत्रं जुहोति इति वाक्यं किं करोति? प्रथमतः अग्निहोत्रहोमो नाम कश्चन होमो वर्तते इति बोधयति। तावत् तस्य कार्यं समाप्तम्। अनन्तरं सः अग्निहोत्रहोमः काम्यो वा नित्यो वा इत्युक्ते काम्योऽपि भवति नित्योऽपि भवति। नित्याग्निहोत्री इति श्रुतं वा न वा? नित्याग्निहोत्री इति प्रतिदिनम् अग्निहोत्रं करोति इत्यभिप्रायेण न, नित्यम् अग्निहोत्रं करोति। नित्यं नाम प्रतिदिनं क्रियमाणम् इत्यर्थो न, अवश्यकर्तव्यम् इत्यर्थः। नित्याग्निहोत्रं वर्तते, काम्याग्निहोत्रं च वर्तते। तत् कथं ज्ञायते इत्युक्ते अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्येन स्वर्गरूपफलोद्देशेन अग्निहोत्रस्य विधानात् अग्निहोत्रस्य काम्यत्वं ज्ञायते। एवमेव यावज्जीवम् अग्निहोत्रं जुहोति इति वाक्येन जीवनमेव निमित्तीकृत्य अग्निहोत्रं जीवति वा अग्निहोत्रं कर्तव्यम् इत्येवं विधानं कृतम्। तस्मात् तस्य नित्यत्वं ज्ञायते। इतः परं दध्ना जुहोति इति वाक्यमस्ति। दध्ना जुहोति, पयसा जुहोति इत्यादीनि वाक्यानि वर्तन्ते। तानि वाक्यानि किं कुर्वन्ति इत्युक्ते विकल्पितानि अनेकानि द्रव्याणि विदधति। तानि वाक्यानि दधि, पयः इत्यादीनि द्रव्याणि भवन्ति। तन्मध्ये अन्यदपि एकं वाक्यमस्ति, दध्ना इन्द्रियकामस्य जुहुयात् इति। अस्य अर्थः वक्तव्यः। दध्ना इन्द्रियकामस्य जुहुयात्। अत्र के शब्दाः वर्तन्ते? दध्ना इति शब्दः वर्तते। अनेन शब्देन किं ज्ञायते? दधिकरणम् इति ज्ञायते। किं प्रतिकरणम् इति आकाङ्क्षा भवति। किं प्रतिकरणम् इत्युक्ते कस्यचित् फलस्य करणम् इति वक्तव्यम्। इन्द्रियकामस्य इति शब्दः तत्र अस्ति। इन्द्रियकामना इत्युक्ते इन्द्रियं पुष्टं भवतु इति यस्य कामना सः इन्द्रियकामना। अत्र इन्द्रियं सर्वस्यापि अस्ति एव। इन्द्रियं जनयितुं होमस्य उपयोगो नास्ति। दध्नः उपयोगः दधिलेपनं कर्तव्यम् इत्यर्थो न। तत् कर्तुं शास्त्रान्तरं वर्तते। अस्मिन् शास्त्रे तस्य उपदेशो न। इदं किमपि अदृष्टार्थम् उपदेशं करोति। दृष्टद्वारा आयुर्वेदशास्त्रविषये यदुच्यते तन्न, अदृष्टद्वारा उपदेशं करोति। अदृष्टद्वारा इन्द्रियपुष्टिं प्रति दधिकरणत्वेन विधीयते इति। तर्हि इन्द्रियपुष्टिः तत्र फलम् इति ज्ञायते इन्द्रियकामः इति शब्देन। लक्षणया इन्द्रियपुष्टिः फलम् इति लभ्यते। तर्हि इन्द्रियपुष्टिः अथवा इन्द्रियम् इति वदामि इदानीं सौकर्याय। इन्द्रियरूपफलोद्देशेन दधि विधीयते इति अर्थः लभ्यते। इदानीं दध्ना इन्द्रियकामस्य जुहुयाद् इत्यत्र जुहुयाद् इति एका भावना प्रतीयते। तस्याः भावनायाः भाव्याकाङ्क्षायां भाव्यत्वेन किम् अन्वेति? इन्द्रियं। तर्हि इन्द्रियं भावयेत् एकः अंशः तस्य। इतः परं करणाकाङ्क्षा केन भावयेत्? दध्ना तृतीया अस्ति जातं। दध्ना इन्द्रियं भावयेत् इति एवं वाक्यार्थः सामान्यतः लब्धः। इदानीं दध्ना इन्द्रियं भावयेत् इति श्रुत्वा अस्माभिः किम् अवगन्तव्यम् इति एका शङ्का भवति। तर्हि 4:15 जातं। कथमस्ति अत्र इदानीम्? आगमनपर्यन्तं कर्तुं शक्यते। समीचीनं। मम क्लेशः नास्ति। तेषामेव क्लेशो भवति। मम तु कथनं जीवने सर्वदा वर्तते, अतः क्लेशो नास्ति। भवतां श्रवणे एव क्लेशः स्यात्। मम कोऽपि क्लेशः नास्ति। मम इदमेव कार्यमस्ति सर्वदा। अत्र उपविश्य नोच्यते चेत् अन्यत्र उपविश्य उच्यते तावदेव। दध्ना इन्द्रियं भावयेत् इति वाक्यार्थबोधः जातः। इदं श्रुत्वा अस्माभिः किम् अवगन्तव्यं? दध्ना किमपि कर्तव्यमिति नोच्यते। दध्ना इन्द्रियं जनयितुं शक्यते वा? दध्ना कथम् इन्द्रियं जनयितुं शक्यते? तदा अस्माकम् अदृष्टद्वारा इति। दृष्टद्वारा न, अदृष्टद्वारा दध्ना इन्द्रियं जननीयं चेत् इन्द्रियपुष्ट्यर्थम् एकम् अदृष्टम् अस्माकम् अपेक्षते। दृष्टद्वारा न। दृष्टद्वारा चेत् दध्नः लेपनं
कर्तव्यं स्यात् तद् नोच्यते अत्र तदस्मिन् शास्त्रे तस्य सः विषयो न इति मया पूर्वमेव उक्तं तर्हि दधि अदृष्टद्वारा इन्द्रियं जनयिष्यति इति वयम् अर्थं स्वीकुर्मः तर्हि दध्ना इन्द्रियं जनयितुम् इत्युक्ते इन्द्रियपुष्टिं जनयितुं किं कर्तव्यं केवलं दधि स्थाप्यते चेत् पर्याप्तं वा गृहे दधि सम्यक् कृत्वा आतञ्चनं कृत्वा दधिधर्माय स्थापितम् अथवा किं कर्तव्यं तद् भक्षणीयं वा लेपनीयं वा अथवा तूष्णीं स्थाप्यते चेत् पर्याप्तं वा आलोचनीयम् अत्र भक्षणं लेपनं वा अत्र न प्रसक्तं तर्हि तूष्णीं स्थाप्यते चेत् इन्द्रियपुष्टिर्भवति इति अभिप्रायो वा तथा चेत् इदम् अग्निहोत्रप्रकरणे आनीय किमर्थं पठनीयम् अग्निहोत्रप्रकरणे अयम् उपदेशः कर्तव्यः क्रियते तत्र जुहुयात् इत्यपि वाक्यमस्ति पदमस्ति दध्ना इन्द्रियकामस्य जुहुयात् इति अस्ति तर्हि दध्ना होमोऽपि कर्तव्यः इति ज्ञायते तूष्णीं दधि तत्र निर्माय स्थाप्यते चेत् प्रयोजनं नास्ति दध्ना होमः कर्तव्यः तदानीं किञ्चित् अदृष्टं भवति तेन अदृष्टेन इन्द्रियपुष्टिर्भवति इति वाक्यस्य अभिप्रायः इति अस्माभिः अवगन्तुं शक्यते परन्तु एतावता अस्माकं तृप्तिर्न जाता वा इत्युक्ते सामान्यजनानां तृप्तिर्भवति परन्तु मीमांसकानां तत्र तृप्तिर्न भवति यतः इदानीम् इन्द्रियपुष्ट्यर्थम् अपेक्षितम् अदृष्टं होमात् जायते वा दध्नः सकाशात् जायते वा इति शङ्का पुनः तिष्ठति पूर्वं कथं वाक्यार्थनिरूपणं कृतम् इत्युक्ते इन्द्रियं भावयेत् केन इत्याकाङ्क्षायां दध्ना इति तृतीया अस्ति दध्ना होमं भावयेत् इत्येव तर्हि दध्नः खलु इन्द्रियपुष्टिं प्रति करणत्वं वक्तव्यं न तु होमस्य होमः नाम कः अयं होमः नूतनः कश्चन होमो वा न अग्निहोत्रहोम एव अग्निहोत्रप्रकरणे इदं वाक्यमस्ति तस्मात् अयं होमः नाम अग्निहोत्रहोमापेक्षया अन्यः न भवति अयमेव अग्निहोत्रहोमः तर्हि कः अभिप्रायः आयाति सरलतया वदामश्चेत् किमस्ति एतावदेव अस्ति अग्निहोत्रहोमं कश्चित् दध्ना करोति चेत् तस्य इन्द्रियपुष्टिर्भवति इत्येव सामान्यतः वाक्यार्थः स एव अग्निहोत्रहोमः अन्येन केनचित् द्रव्येण क्रियते चेत् इदं फलं नास्ति स एव अग्निहोत्रहोमः यदि दध्ना क्रियते तर्हि इन्द्रियरूपं फलं भवति इति विषयस्तु स एव परन्तु अत्र कश्चन विशेषः कः इत्युक्ते इन्द्रियपुष्टिः इति यदुच्यते तत् होमस्य फलं वा दध्नः फलं वा एवं शङ्का भवति वा इत्युक्ते भवति इन्द्रियपुष्टिः होमस्य फलं वा अथवा दध्नः फलं वा झटिति होमस्य फलम् इति किल वक्तव्यं परन्तु तथा न होमः नाम कः होमः अयम् अग्निहोत्रहोमः तस्य किं फलम् इति अन्येन वाक्येन उक्तम् अग्निहोत्रहोमस्य किं फलम् इति इदानीम् अस्माकम् आकाङ्क्षा एव नास्ति अग्निहोत्रम् अतएव मया वाक्यद्वयं पूर्वमेव उदाहृतम् अग्निहोत्रं जुहुयात् स्वर्गकामः अथवा नित्यविधिरस्ति यावज्जीवम् अग्निहोत्रं जुहुयात् तत्र पापक्षयः फलं भवति एवञ्च अग्निहोत्रहोमस्य किं फलम् इति अस्माकम् आकाङ्क्षा अस्ति भोः एवं स्थिते इन्द्रियपुष्टिः इति एतद् अग्निहोत्रहोमस्य फलम् इति न वक्तव्यं किन्तु दध्नः फलम् इति वक्तव्यम् एवं दध्नः फलम् इति वक्तव्यं तदानीं दध्ना इति तृतीया तत्र युज्यते इत्यपि सम्यक् एवञ्च अग्निहोत्रहोमस्य इयम् इन्द्रियपुष्टिः फलम् इति अत्र अभिप्रायो न तर्हि अग्निहोत्रहोमः न कर्तव्यो वा कर्तव्यः इत्युक्ते विषयः पूर्वोक्त एव दध्ना अग्निहोत्रहोमः क्रियते चेत् इन्द्रियपुष्टिः भवति अदृष्टद्वारा इत्यस्य अर्थः कः अग्निहोत्रहोमात् अदृष्टं जायते इति न दध्नः सकाशात् अदृष्टं जायते अयं मीमांसकानां तत्र विशेषः होमाश्रितेन दध्ना इन्द्रियं भावयेत् इति वाक्यार्थबोधो वक्तव्यः इति तत्र निर्णयः कृतः होमस्य इन्द्रियपुष्टिं प्रति साक्षात् करणत्वं नास्ति इन्द्रियपुष्टिं प्रति करणत्वं दध्नः एव होमस्तु तत्र सहकारी भवति होमस्य सहकारित्वम् एवमपि वर्तते बहुत्र काचन क्रिया द्रव्यस्य सहकारिणी भवति क्रिया सहकृतेन द्रव्येण फलं भवति एवं लोके बहुत्र परीक्षितुं शक्यते कुत्रचित् क्रियया एव फलं भवति एवञ्च क्रिया वर्तते काचन इति कृत्वा सर्वत्र क्रियायाः फलम् इति नियमो नास्ति
खण्डं समापितं तर्हि आगतः एवं तर्हि अत्र उपसंहारं करोमि। अयमेव विषयः उच्यते। एवञ्च एतद्रीत्या वयं पश्यामश्चेत् अत्र आश्रयत्वेन धात्वर्थस्य भावनायां सम्बन्धः इत्यपि तृतीयः प्रकारः अस्ति। यतः मया पूर्वोक्तरीत्या विचार्यतां तर्हि दध्ना इन्द्रियकामस्य जुहुयात् इत्यस्मिन् वाक्ये भाव्यत्वेन अन्वयः कस्य इन्द्रियस्य, करणत्वेन अन्वयः कस्य दध्नः, होमस्य तर्हि कथम् अन्वयः? होमस्य केवलं सहकारित्वमात्रं न तु करणत्वम् इति स्थिते होमस्य आश्रयत्वेन अन्वयः इत्येकः शब्दः उच्यते। आश्रयत्वेन अन्वयः इत्यस्य तात्पर्यं किम् इत्येतत् सर्वं पश्चात् ग्रन्थे एव विस्तरेण निरूपितमस्ति। केवलं पङ्क्तिं पठामि। तथा हि दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र न तावत् होमो विधीयते। अत्र होमो न विधीयते। यतः होमः विधीयते इत्युक्ते नूतनः होमः अयं स्यात्, तर्हि प्रकरणविच्छेदः भविष्यति। तस्मात् होमो नात्र विधीयते। तस्य होमस्य वचनान्तरेण विहितत्वात्, यतः अग्निहोत्रहोम एव अयं, सः होमः अग्निहोत्रं जुहोति इति वचनान्तरेण विहितः, तर्हि होमस्य फलसम्बन्धः विधीयते वा इत्युक्ते नापि होमस्य फलसम्बन्धः गुणपद अनर्थक्यापत्तेः। दध्ना इति पदं व्यर्थं स्यात्, नापि गुणसम्बन्धः। होमस्य गुणसम्बन्धो विधीयते इति वक्तुं शक्यते वा? न शक्यते। यदा तदानीं फलपदं व्यर्थं स्यात्, इन्द्रियकामः इति पदं व्यर्थं स्यात्। तस्मात् किं कर्तव्यं? नापि उभयसम्बन्धं विधत्ते प्राप्ते कर्मणि अनेकविधाने वाक्यभेदावत्ते। उभयं विधीयते इत्यपि न शक्यते। तस्मात् किं कर्तव्यम् इत्युक्ते अस्य उपसंहारः दूरे वर्तते, पुनः मध्ये अन्यत्र गतं। तस्मात् किं कर्तव्यम्? अत्र धात्वर्थम् आश्रित्य धात्वर्थम् अवलम्ब्य इत्युक्ते होमाश्रितं दधि, होमं प्रति जनकत्वेन अभिमतं यत् दधि तद् अदृष्टद्वारा इन्द्रियपुष्टिरूपं फलम् उद्दिश्य विधीयते इत्येवम् अर्थो वक्तव्यः। तर्हि अत्र किं जातम् इत्युक्ते धात्वर्थस्य आश्रयत्वेन अन्वयः इति नूतनप्रकारः। तस्मात् अस्य निगमनवाक्यं दूरे वर्तते। तत् सिद्धं धात्वर्थस्य न करणत्वेनैव अन्वयः इति। किं तर्हि? क्वचित् करणत्वेन, क्वचित् साध्यत्वेन, क्वचित् आश्रयत्वेन इति अस्य विचारस्य निगमनवाक्यं। मध्ये पुनः एकः प्रासङ्गिकविचारः लभ्यते। तं विचारम् अग्रे यः आचार्यः पाठयिष्यति सः वदिष्यति इति चिन्तयामि। अद्य प्रातः अस्मद्गुरुचरणानां देवनाथाचार्याणां सविधे भाषितवान्। एतान् अधिकृत्यैव अहं प्रथमं फ़ोन् कृतवान्, ते नैव अटेण्ड् कृतवन्तः। अनन्तरं स्वयं ते मत्कृते फ़ोन् कृतवन्तः। तदानीम् उक्तवान्, भवद्भिः मीमांसाशास्त्रं महेश्वरस्य कृते पाठितं, सा कृषिः सफला जाता, अद्भुतरूपेण व्याख्यानं कृतम् इति मया उक्तं। ते उक्तवन्तः, मया पाठितं सत्यं, परन्तु सः अतिसूक्ष्ममेधावी, स्वयं तैः उक्तं, मया नैव अतिशयोक्ति नैव तैरुक्तम् एतत्। सः सूक्ष्ममेधावी, अतः स्वबुद्ध्या अद्भुतरूपेण व्याख्यानं कृतवान्, यतः परह्यः तत्र वाक्यार्थः जातः मद्रास् संस्कृतकलाशालायां। तदानीं मया किमपि न ज्ञायते, तैरुक्तम् एतत्। अद्वैतभिः अविद्या इति अङ्गीक्रियते खलु, भावरूप अविद्या ज्ञानमिति। तद्विषये सार्ध एकवादनं वाक्यार्थः कृतः एतैः। तत्र मणिद्राविडशास्त्रिणः, अस्माकं गुरुचरणाः देवनाथाचार्याः, इतोपि अन्ये विद्वांसः आसन्। तेषां पुरतः वाक्यार्थं कृतवन्तः इमे। तदानीं बहवः प्रश्नाः पृष्टाः। सर्वेषामपि प्रश्नानां यथोचितम् अद्भुतरूपेण उत्तराण्यपि दत्तानि एतैः। पश्यतु तस्य ज्ञानं कथं परिणतं भवति इति। यतः 15 वर्षेभ्यः अत्र अयं छात्रः आसीत्, अयम् अधुना एते आचार्याः जाताः इति अस्माकं सन्तोषाय भवति। अत्र नाम ज्ञानं कथं परिमितं भवति इति तावत् सन्तोषाय भवति। अस्मत् प्रार्थनाम् अङ्गीकृत्य अत्र छात्राणां मुखं पश्यामि चेत् एते एव 15 दिनेषु पाठयन्ति चेत् समीचीनं भवति इत्येव चिन्त्यते सर्वैः। एवं रीत्या एतैः पाठितम्। अतः
परन्तु एतेषाम् अवकाशो नास्ति। वयं सिद्धाः स्मः, तान् आमन्त्रणं कर्तुं वयं सिद्धाः एव भवामः, तथापि एतेषाम् अवकाशः नास्ति। एकमेव दिनम् आगमिष्यामि इत्युक्तवन्तः प्रथमम्। अनन्तरम् अहमेव उक्तवान् द्वितीयदिने सायङ्काले आगच्छन्तु, एवं तृतीयदिने पूर्णतया पाठयन्तु। कक्ष्यात्रयं स्वीक्रियते चेत् अस्माकमपि सन्तोषाय, छात्राणामपि सन्तोषाय, नाम बहुधा श्रोतव्यं, बहुभ्यः श्रोतव्यं। बहवः आचार्याः आगच्छेयुः, भवादृशाः आगच्छन्ति चेत् सन्तोषाय इत्युक्तम् अङ्गीकृतवन्तः, सम्यक् पाठितवन्तः। अधुना एतेषां कक्ष्या समाप्ता। एतेभ्यः पुनः पुनः धन्यवादान् व्याहरामः वयम्। अधुना एतेषां सम्माननं भवति। पुनः पुनः धन्यवादाः व्याक्रियन्ते तेभ्यः, सन्तोषाय भवति। पुनः आगामिनि संवत्सरे न्यायप्रकाशस्य उत्तरभागः भविष्यति। तदानीमपि एतान् आह्वयामः, तदापि एते अवश्यम् आगमिष्यन्ति, आगत्य अवश्यं पाठयेयुः इति विश्वासः। सन्तोषः। श्वः कदा? 8:00 8:00 एव पुनरायात् महाकपिः इतिवत् श्वः अहमेव आगमिष्यामि। तदानीं